ध्येयं सदा परिभवघ्नमभीष्टदोहं तीर्थास्पदं शिवविरञ्चिनुतं शरण्यं भृत्यार्तिहं प्रणतपालभवाब्धिपूतं वन्दे महापुरुषते चरणारविन्दं वन्दे महापुरुषते चरणारविन्दम्। गतदिने वेदस्तुति नामकस्य अध्यायस्य यः 15 श्लोकः वर्तते तत्र कानि कानि पदानि सन्ति तेषां पदानां अर्थाश्च के सन्ति इति सामान्येन प्रतिपादितम्। अद्य वाक्यार्थः खण्डान्वयक्रमेण विचार्यते। अत्र प्रथमं वाक्यं वर्तते अवयन्ति इति प्रथमवाक्यस्य क्रियापदं विराजते। अवयन्ति जानन्ति विदन्ति ज्ञानं कुर्वन्ति। अत्र प्रश्नः भवति के अवयन्ति के जानन्ति काः जानन्ति अथवा कानि जानन्ति। क्रियापदं तु वर्तते किन्तु कर्तृपदम् अत्र चरणे नास्ति। अतः कर्तृपदम् अत्र अन्वेषणीयम्। तत्कर्तृपदं ऋषयः इति भवितुम् अर्हति। श्रीधरस्वामिना अत्र नोक्तं किं वर्तते कर्तृपदम् इति, किन्तु तेषां व्याख्यानतः प्रतीयते यत् अस्मिन् पद्ये उपात्तं ऋषय इति पदमेव कर्तृबोधकं विद्यते। ऋषयः जानन्ति। मंत्रस्य द्रष्टारः प्रामाणिकाः आप्ताः ये पुरुषाः ये वस्तुतत्वं साक्षात्कृतवन्तः रागद्वेषादिहीनाः। अतः कदापि प्राणसंकटेपि ये असत्यं न वदन्ति ते ऋषयः मंत्रद्रष्टारः। अथवा ऋषि शब्दः वेदपरः तो ऋषयः वेदाः अवयन्ति जानन्ति। वेदानां यदि अपौरुषेयत्वं तदा तत्र रागादि संबंधाभावात्
न अप्रामाण्यस्य शंकायाः लेशोपि। यदि भगवतः भारतीरूपाः इमे वेदाः पौरुषेयाः तदापि भगवत्सम्बन्धित्वेन अप्रामाण्यस्य शंकायाः लेशोपि न संभाव्यते। अतः एवं वाक्यार्थः जातः ऋषयः वेदाः तद्द्रष्टारः पुरुषाः आप्ताः पुरुषाश्च जानन्ति। अत्र कर्मणः प्रश्नः भवति। किं जानन्ति, किम अवयन्ति। तर्हि कर्म वर्तते अत्र एतत् इदम्। इदं शब्देन सर्वप्रत्यक्षीभूतं जगत् गृह्यते इति पूर्वमपि प्रतिपादितम्। अत्र प्रसंगवशात् जगदन्तर्भूताः ये इंद्रादयः देवाः सन्ति। यतो हि अवतरणवाक्ये प्रश्नः कृतः। श्रुतयः इंद्रमपि वदन्ति यत् अयम् इंद्रः यातस्य चेतनस्य अवसितस्य अचेतनस्य स्थावरजंगमात्मकस्य लोकस्य वर्तते राजा। एवं अन्यत्रापि अस्ति। धाता यथा पूर्वम् अकल्पयत्। सूर्य आत्मा जगतस्तस्थुकश्च सूर्यः एव परिदृश्यमानः यः सूर्यः स जड़चेतनात्मकस्य जगतः आत्मा। एवं श्रुतिवाक्यैः इंद्रादयः सूर्यादयः एवं धाता ब्रह्मा च एते देवाः प्रतिपाद्यन्ते। एवं प्रकृतिः यत् प्रधान शब्देनोच्यते परमाणवः एतादृश्यः नानाश्रुतयः समुल्लसन्ति यत् एवं प्रतिपादयन्ति। अतः अत्र एतत् पदेन इंद्रादयः ये सन्ति ते ग्राह्याः। अतः स्वामी लिखति इंद्रादि सर्वम् अवजानन्ति। इंद्रादयः ये सन्ति तान् अवगच्छन्ति। कीदृशम् एतत् इंद्रादि सर्वम्
उपलब्धम इति विशेषणं वर्तते कर्मणः। उपलब्धम प्राप्तम ज्ञातम दृष्टम श्रुतिवाक्यैः बोधितम एवं च प्रत्यक्षतया अनुभूतम कार्यरूपम जगत कारणात्मकम अनुमितम च जगत एवं उपलब्धम प्रमाणैः अवगतम यत एतत् वर्तते इंद्रादि सर्वं तत् उपलब्धम इंद्रादि सर्वं एतत् पदस्य अर्थः इंद्रादि सर्वं अवयन्ति। ऋषयः उपलब्धम एतत् इंद्रादि सर्वं जानन्ति अतएव तथा प्रतिपादयन्ति। अत्र कर्मणः एतत् इति पदेन प्रतिपादितस्य इंद्रादि सर्वरूपस्य कर्मणः विशेषणं पुनः अपरं वदति। तत्र अस्ति उपलब्धम एतत् किं विदन्ति कीदृशं विदन्ति तर्हि अत्र पदम् आगच्छति बृहत् वदन्ति बृहत् अवयन्ति। बृहत् शब्दस्य ब्रह्म परमात्मा इत्यर्थः। प्रामाणिकाः ऋषयः उपलब्धम इंद्रादि सर्वं ब्रह्म एव अवगच्छन्ति। ब्रह्मणा अभिन्नं जानन्ति। अत्र बृहत्पदबोध्यत्वम् इंद्रादिषु विधीयते। उपलब्धम इंद्रादि सर्वं अत्र सिद्धत्वेन उद्देश्यं वर्तते। तत्र बृहत् इति बृहत्पदवाच्यत्वम् अर्थात् ब्रह्मणा अभेदम् अत्र विधेयत्वेन प्रतिपादयति भगवान् व्यासः। तर्हि अस्य प्रथमस्य वाक्यस्य अर्थः जातः ऋषयः उपलब्धम् एतत् इंद्रादिरूपं सर्वं जगत् बृहत् अवगच्छन्ति। ब्रह्मणा अभिन्नं साक्षात्कुर्वन्ति। अवगच्छन्ति इत्यत्र ऋषिपक्षे साक्षात्कारः अर्थः अत्र द्रष्टव्यः। यतो हि साक्षात्कृतधर्माणः ऋषयः बभूवुः इति वचनं वर्तते। तर्हि प्रश्नः इंद्रादि सर्वं कस्मात् कारणात् बृहता ब्रह्मणा अभिन्नं साक्षात्कुर्वन्ति
अवयवन्ति तर्हि अस्ति अवशेषतया। ह्यः एव उक्तम् अवशेष शब्दस्य अत्र अवशिष्यमानम् इत्यर्थः। शेष शब्दः इह कर्मघयन्तः। यथा सिद्धांत कौमुद्यां बहुत्र लभ्यते शेषम रामवत्, शेषम हरिवत्। तो शेषम अत्र भावे यदि घय स्वीक्रियते तर्हि अर्थः सम्यक् न भवति। तो शेषम राम शब्दात् अवशिष्टम यत् वर्तते शब्दस्वरूपम तदपि एवमेव भवति इति विज्ञेयम्। तो यह यत् अवशिष्यते तद् वर्तते अवशेषम्। जगतः प्रलये यदा इंद्रादयः देवाः न भवन्ति तदा अवशेषं यत् तत्त्वं भवति तदेव वस्तुतः सत्यं वर्तते। एवं च घटशरावादीनां विकाराणाम् अपाये शेष रूपा भवति मृत्तिका। तथैव इंद्रादीनामपि अभावे भगवान् एव परमात्मा एव ब्रह्म एव शिष्यते। तस्य ब्रह्मणः सद्रूपेण अनुभवः अस्माभिः अस्मिन् शरीरे अस्मिन् जीवनेपि कर्तुं शक्यते। वयम् एवं विचारयामः अहम् अस्मि अहं नास्मि इति कस्यचिदपि प्रत्ययः न भवति। तथैव पृथिवी अस्ति, जलम् अस्ति, इंद्रादयः देवाः सन्ति। सर्वत्र असधातोः प्रयोगः। तो सत्ता सर्वत्र प्रतीयते, किंतु सत्तावन्तः ये विराजन्ते पृथिव्यादयः ते व्यभिचरन्ति। अहमिति देहाभिमानः यः वर्तते देहः अपि व्यभिचरति, किंतु असधातुना। बोध्यमाना या सत्ता सा सत्ता ब्रह्म एव सच्चिदानंदमयः एव परमात्मा। अतः सद्रूपेण अन्वयः अनुभूतिः सर्वैः एव कर्तुं शक्यते। किंतु यदा एते सर्वे इंद्रादयः व्यावहारिकसत्तावन्तः परमार्थसत्तायां विलीनाः भवन्ति तदा इंद्रादयः अपि ब्रह्मरूपाः एव भवन्ति। अतः अवशेषतया कार्ये समाप्तेपि कार्यस्य अपगमेपि यत् शेषं भवति तदेव भवति वस्तुतः कारणम्। अतः प्रलये महाप्रलये सर्वं यदा नष्टं भवति तदा एकमेव तत्त्वं परमात्मा शेषः भवति। अतएव दशमस्कन्धस्य
कृष्ण जन्मनि देवकी वदति नष्टे लोके द्विपरार्धावसाने भूतेषु सर्वेषु आदिभूतं गतेषु त्वमेवेकः शिष्यसे शेषसंज्ञः। शेषः भवति परमात्मा, अतएव तस्य नाम शेष इत्यपि वर्तते। त्वमेवैकः शिष्यसे शेषसंज्ञः इति देवत्या भगवतः स्तुतिः विहिता। अत्रापि उच्यते अवशेषतया एतत् सर्वं ब्रह्म एव वर्तते। इंद्रादयः शेषाः न भवन्ति। अन्तिमं चरमं तत्त्वं शेषः परमात्मा। अतः प्रथमः वाक्यार्थः जातः ऋषयः अवशेषतया सर्वेषां इंद्रादितत्त्वानां समस्तस्य जगतः ब्रह्मरूपेण परमात्मरूपेण अवशेषतया एतत् इंद्रादि सर्वमपि परमार्थतः बृहत् एव ब्रह्म एव जानन्ति अवगच्छन्ति। अतएव स्वामी लिखति बृहतः एव अवशेषतया अवशिष्यमानत्वेन इंद्रादयः अपि ब्रह्मरूपेणैव अवशिष्टाः भवन्ति। अतः एतत् सर्वम् इंद्रादि सर्वं ऋषयः बृहत् अवयन्ति। ऋषयः अवशेषतया उपलब्धम् अनुभूतं प्रमाणान्तरेण प्रतिपादितं ज्ञातम् एतत् इंद्रादि सर्वं बृहत् अवगच्छन्ति। अतः वयं श्रुतयः यत् इंद्रादीनां माहात्म्यं प्रतिपादयामः तत्र वस्तुतः इंद्रादिरूपेण भवानेव तत्र वर्तते, त्वमेव वर्तसे। अतः अस्माकम् इंद्रादिवर्णनम् अपि त्वत्परमेव विराजते। इंद्रादयः त्वदभिन्नाः एव, त्वमेव इंद्रादिरूपेण त्वमेव जगद्रूपेण मायया भिन्नवत् आभासि। एवं प्रथमः वाक्यार्थः अत्र प्रतिपादितः। अत्र अस्य साधकं वाक्यार्थम् अपरं वदति यत्र दृष्टान्तः दीयते तत्र द्वितीये वाक्ये वर्तते कर्तृपदम् उदयास्तमयौ। अत्र क्रियापदं नास्ति, अतः क्रियापदाभावे अस्ति भवति इति क्रियापदं स्वयमेव समायाति। यतो हि कस्यचिदपि पदार्थस्य सत्तातः व्यभिचारः न भवति, सत्ता भवति। अतः उदयश्च अस्तमयश्च भवतः उत्पत्तिः प्रलयः
उत्पत्ति वर्तते, अभिव्यक्ति इंद्रिय गोचरतापत्ति और पुनः अस्तमय अदर्शनम इंद्रियातीतत्वम अयमेव वस्तुतः उत्पत्ति विनाश रहस्यम। विनाशे सत्यपि तत्वं न हन्यते। अतएव भगवता पाणिनिना नस अदर्शने इति उक्तम। कश्चित् पदार्थः अस्माकं इंद्रियाणाम् अविषयः यदा भवति कदाचित् तस्य इंद्रियगोचरतायाः संभावना न भवति, तदैव उच्यते अयं पदार्थः नष्टः। अतः उदयः अस्तमयश्च भवतः। उदयास्तमयौ भवतः कस्य तो अस्य इंद्रादि रूपस्य जगतः उदयः अस्तमयश्च भवतः। उत्पत्ति प्रलयश्च भवतः। कस्मात् भवतः तर्हि उच्यते यतः। यस्मात् यत्पदेन अत्र पूर्वोक्तम बृहदिति परामृश्यते। यस्मात् बृहतः ब्रह्मणः उत्पत्ति प्रलयो भवतः। अस्य सर्वस्य विधिपर्यन्तस्य जगतः। अतएव भगवता श्रीमद्भगवद्गीतायाम् उक्तम् आ ब्रह्म भुवना लोकाः पुनरावर्तिनोऽर्जुन। ब्रह्म पर्यन्तम् यदेतत् जगत् तत् पुनरावर्ती वर्तते, उत्पत्ति प्रलयवत् वर्तते। तो यस्मात् उत्पत्ति प्रलयो भवतः, यस्मात् बृहतः उत्पत्ति प्रलयो भवतः। यस्य पदार्थस्य येषां पदार्थानां यस्मात् उत्पत्ति भवति यस्मिंश्च प्रलयः भवति, ते सर्वे पदार्थाः वस्तुतः स्वकारणात् उपादानात् अभिन्नाः एव भवन्ति। तो यतः बृहतः उदयास्तमयौ भवतः। तर्हि पुनः प्रश्नः भवति, बीजात् अंकुरः भवति, अंकुरात् पत्रे भवतः, एवं च स्तंभः भवति, शाखाः भवन्ति। तद्वत् किं मत्तः अर्थात परमात्मनः एतत् जगत् उत्पद्यते। यदि एवं मन्यते तर्हि ब्रह्मणि अनित्यतायाः आपातः भवति। बीजं यदा नष्टं भवति तदैव अंकुर रूपं स दधाति। अतः अंकुरे सति बीजस्य सत्ता यथा विच्छिन्ना भवति तथैव किम् इंद्रादि रूपेण जगद रूपेण
यदि अहम परमात्मा भवामि तदा मदीया सत्ता अस्ति अथवा न अस्ति इति भगवत पक्षतः श्रुतिः प्रति प्रश्नाः कर्तुं शक्यन्ते। अतः श्रुतयः वदन्ति नैनै अविकृतात् यतः बीजं यथा विकृतं भवति तथा नास्ति। अतः अविकृतात् विकाररहितात् यतः यतः बृहतः भवन्ति। यतो हि भवान् अथवा ब्रह्म अस्य जगतः विवर्त रूपस्य अस्य जगतः अधिष्ठानं वर्तते। न तु ब्रह्मणः जगद्रूपेण तथा परिणामः भवति यथा बीजस्य अंकुरादिरूपेण परिणामः भवति। अतएव विवर्तवादः यत्र स्वीकृतः इदं समस्तं इंद्रादि दैवतं वस्तुतः विवर्त रूपं वर्तते। तत्र दार्शनिकाः विदन्ति एव परिणामः यः भवति तत्र परिणामे मूलकारणस्य परिवर्तनं भवति। अतएव परिणाम विवर्तयोः तत्र लक्षणं कृतं वर्तते यत् कारण सत्ता समान सत्ताकः यः अन्यथा भावः भवति अन्य रूपग्रहणं भवति स परिणामः कथ्यते। यथा बीजं व्यवहारे सत्यं भवति अंकुरात् प्राक् बीजं सत्यं व्यावहारिकी सत्ता वर्तते बीजस्य। बीजात् यथा यदा अंकुरः उत्पद्यते तदा अंकुरस्यापि सत्ता या भवति सापि व्यावहारिकी वर्तते। अंकुरः कार्यं वर्तते बीजं कारणं वर्तते। अत्र बीजस्य यः अन्यथा भावः वर्तते अंकुरः तस्य सत्ता बीजस्य च सत्ता समाना वर्तते। अतः उच्यते कारणसत्ता समसत्ताकः अन्यथा भावः विवर्तः भवति। अत्र कारणस्य विकारः भवति बीजस्य विकारः अंकुररूपेण भवति। दुग्धस्य विकारः दधिरूपेण भवति। व्यावहारिके जगति दुग्धम् अपि सत् एवं च दधि अपि सत्। द्वयोः सत्ता व्यावहारिकी समाना वर्तते। एवं विवर्तस्तु तद्भिन्नः कारणसत्ता विषमसत्ताकः अन्यथा भावः विवर्तः अस्ति। कारणस्य सत्ता अन्या भवेत् कार्यस्य सत्ता यदा अन्या भवेत् तदा विवर्तः स्वीक्रियते। यथा अयं दृष्टान्तः प्रसिद्धः वर्तते। सर्वे एवं ये प्रबुद्धाः
ते विदन्ति एव यत अंधकारे रज्जुः सर्परूपेण भासते तत्र रज्जौ अज्ञानात् सर्पः जायते असौ रज्जौ अज्ञानजन्यः यः सर्पः असौ अनिर्वचनीयः वर्तते मरुमरीचौ अज्ञानजन्यं यत् जलं तद अनिर्वचनीयं वर्तते सत्वेन असत्वेन च तस्य निरूपणं न कर्तुं शक्यते यदि मरुमरीचौ सूर्यकिरणे प्रतीयमानं जलं सत् स्यात् तर्हि प्रश्नः भवेत् यत् इदं जलं कस्य जलं वर्तते किं गंगायाः अस्ति अथवा यमुनायाः अस्ति इदं जलं नास्ति इत्यपि वक्तुं न शक्यते यतः प्रतीयते अर्थमन्तरा प्रतीतिः न भवति एवमादयः नैके विचाराः भामत्यां प्रतिपादिताः सन्ति अत्र रज्जुः या वर्तते तस्याः सत्ता व्यावहारिकी वर्तते वस्तुतः रज्जुः व्यवहारे सत्यभूता प्रतीयमानः तु सर्पः प्रदीपादि समागमे सति निवर्तते केवलं तत्र स प्रतिभासते तो सर्पस्य या सत्ता वर्तते सा प्रातिभासिकी उच्यते रज्जोः सत्ता व्यावहारिकी उच्यते अत्र कारणं वर्तते सर्पस्य सर्पस्य अधिष्ठानं वर्तते रज्जुः तत्र रज्जौ सर्पः आभासते तो कारणं वर्तते रज्जुः तस्य सत्ता अस्ति व्यावहारिकी तत्र प्रतीयमानस्य सर्पस्य सत्ता वर्तते प्रातिभासिकी अतः कारण सत्ता भिन्ना कार्य सत्ता भिन्ना तो कारण सत्ता विषम सत्ता कः जह अन्यथा भावः वर्तते रज्जौ सर्पः जह वर्तते स उच्यते विवर्तः एवं समग्रम अत्र रज्जौ कारणे कश्चनापि विकारः न भवति सर्पस्य प्रतीतो सत्यामपि तत्र रज्जुः रज्जुः एव भवति न तु बीजवत् तस्य सत्ता नष्टा भवति तथैव अयं यः वर्तते परमात्मा स जगद्रूपस्य इंद्रादि जगद्रूपस्य विवर्तस्य अधिष्ठानं वर्तते तो विवर्तस्य अधिष्ठानं यद् भवति तत् बीजवत् विकृतं न भवति अतः परमात्मनः विकारापत्तिं वारयितुम् अनित्यतापत्तिं वारयितुम् अत्र अविकृतात् इति विशेषणं दत्तम् अविकृतात् यतः विकाररहितात् विवर्ताधिष्ठानत्वेन विकाररहितात् यस्मात् परमात्मनः अस्य इंद्रादि रूपस्य जगतः उत्पत्ति प्रलयो भवतः अतः इंद्रादयः अपि परमार्थतः त्वमेव न
किंचित अन्यत् वर्तते। अत्र दृष्टान्तः दीयते। मृदि वा मृदि मृत्तिकायां यथा उत्पत्ति प्रलयो भवतः, मृत्तिकायाम् उत्पत्ति प्रलयो भवतः कयोः भवतः? तर्हि केषां भवतः? तो घटसरावादयः। पिंडः पिंडाकारता वर्तते मृत्तिकायाः, तो पिंडः वर्तते। पुनः शिवकाः कपालानि घटाः एवं अन्येपि सरावादयः ये सन्ति। तेषां मृदि यथा उत्पत्ति प्रलयो भवतः घटादीनां, तो घटादयः अपि वस्तुतः मृत्तिका रूपाः एव विराजन्ते। मृत्तिका अपि अविकृता वर्तते। अत्र अविकृतातिथि विशेषणं यतः इत्यस्य दत्तं, किन्तु मृदि अपि यत्र योजनीयं तर्हि विभक्ति लिंग परिणामः अत्र विधेयः। तो मृदि अविकृतायां मृदि वस्तुतः घटसरावादीनाम् उत्पत्तौ अपि मृत्तिकायां वस्तुतः कश्चन विकारः न भवति। विकारः यदि उच्यते तर्हि नाममात्रं विकारः वर्तते। तत्तदाकारेण विद्यमानायाः मृत्तिकायाः केवलं नाम क्रियते कि अयं घटः, अयं शरावः, अयं प्रदीपः इति नाम मात्रम् एव तत्र विकारः वर्तते। अन्यत् किमपि नास्ति। वस्तुतः मृत्तिका एव वर्तते। अतएव श्रीधरस्वामिना श्रुतिः अत्र उपन्यस्ता। वाचारम्भणं विकारो नामधेयं मृत्तिका इत्येव सत्यम्। वाचा वचनमात्रेण आरभ्यमानम् आरम्भः भवति यस्य तत् नामधेयं यत् वर्तते। नाम वर्तते अयं घटः, अयं सरावः इति नाममात्रं यत् वर्तते स एव वस्तुतः वर्तते विकारः। वस्तुतस्तु मृत्तिका एव सत्यं विराजते। तथैव इंद्रादयः इति नाममात्रं केवलं वर्तते विकारः ब्रह्मणि। नाम एव वस्तुतः वर्तते। इंद्रादयः सर्वेपि वस्तुतः ब्रह्मरूपाः एव। एतत् सर्वं जगदपि परमार्थदृशा वर्तते। ब्रह्मरूपम् एव विवर्तस्य सत्ता अधिष्ठानं विना न भवति। विवर्तः अपि वस्तुतः तद्रूपः एव भवति। यथा मृत्तिका रूपः एव घटादिः भवति। एवं मृदि घटसरावादीनाम् उत्पत्ति प्रलयो वा इति उपमावाचकः शब्दः भवन्ति अविकृतायां मृत्तिकायाम्। अविकृतातिथि पंचमी वर्तते, मृदि इति सप्तमी वर्तते। अतः अविकृतायां मृदि इति योजनीयम्। अथवा यदि मृदि इति सप्तमी पंचम्यर्थे स्वीक्रियते तर्हि अविकृतायाः मृदः इति अर्थः करणीयः। एवं मृत्तिका दृष्टान्तेन घटसरावादि दृष्टान्तेन अत्र इंद्रादीनां घटसरावादि स्थानीयता प्रतिपादिता और ब्रह्मणस्तु तत्र मृत्तिकावत् अविकृतत्वम्
उक्तम् अतः श्रुतयः वदन्ति एते इन्द्रादयः अपि भवानेव त्वमेव भासी स वितत्य मायां त्वमेव भासी अतः अस्माकं प्रतिपाद्यः यः कश्चिदपि अर्थः भवति स त्वां न व्यभिचरति। एवं अस्य पद्यस्य यः पूर्वार्धः वर्तते तस्य अर्थः वाक्यार्थः यत्र यथामति प्रतिपादितः अग्रे उत्तरार्धः वर्तते तस्य विषये अग्रिमे दिने प्रतिपादयिष्यते। ओम शांति शांति शांति।